हरि ओम। सर्वेभ्यः भागवत रस रसिकेभ्यः सुप्रभातम्। नमांसि भूयांसि भगवतः परम पुरुषस्य श्री कृष्णस्य द्वाविंशतितमं अवतारं व्याख्यायन् सूतः कथयति। किं कथयतीति? अथासौ योगसन्ध्यायां दस्युप्रायेषु राजसु जनिता विष्णुयशसो नाम्ना कल्किर्जगत्पतिः नाम्ना कल्किर्जगत्पतिः। सूत आह हे शौनकादयो विप्राः युगसन्ध्यायां दस्युप्रायेषु राजसु। अर्थात यदा कलियुगस्य अन्तिमे काले राजानः प्रायशः दस्युः लुण्ठकाः भविष्यन्ति, तदा कल्किर्जगत्पतिः विष्णुयशसो नाम्ना जनिता। अर्थात तदा स्वयं विष्णोरेव कल्किरूपेण विष्णुरेव कल्किरूपेण अवतारं ग्रहीष्यति इति। तथा च तस्य पितुर्नाम विष्णुयशः ब्राह्मण इति भविष्यति। अवतारोऽयं भगवतः द्वाविंशतितमो वर्तते। कथनस्य भावोऽयं यत् भगवतः श्रीविष्णोः द्वाविंशतितमो अवतारः कल्कि अवतारः। तस्य पितुर्नाम श्रीविष्णुयशः। अयम् अवतारः कलियुगान्तःकाले भविष्यति इति सूचितः भगवता वेदव्यासेन। श्रीमद्भागवतशास्त्रे भगवतः द्वाविंशतिः अवताराणां वर्णनं कृतमस्ति। केचन विद्वांसः हंसावतारं तथा च हयग्रीवावतारं स्वीकृत्य चतुर्विंशतिः अवतारान् स्वीकुर्वन्ति। केचन विद्वांसः भगवतः श्रीकृष्णस्य उपरोक्तविंशति अवतारान् स्वीकृत्य शेषावतारचतुष्टयं श्रीरामकृष्णस्य अंशावतारान् स्वीकुर्वन्ति इति। तेषां कथनमस्ति यत् श्रीकृष्णस्तु स्वयं पूर्णपरमेश्वरः इति, पूर्णब्रह्म अस्ति इति। स तु अवतारो न अपि तु अवतारी वर्तते। तस्य चत्वारः अंशाः इत्थं सन्ति। प्रथमः केशावतारः, केशी नामक दैत्यहन्ता। सुतपा ऋष्णि अनयोः कृपां कृत्वा तेन रामावतारः गृहीतः। अयं द्वितीयावतारः। तृतीयो अवतारः संकर्षण बलरामेति। चतुर्थो अवतारः परब्रह्मेति। एभ्य चतुरभ्य एभ्य चतुर्भ्य भिन्न रूपेण विशिष्ट रूपेण पंचमस्तु साक्षात् भगवान् वासुदेव इति। इत्थं मया अत्र भगवतः चतुर्विंशतिः अवताराणां वर्णनं कर्तुं प्रयासः कृतः। सर्वेपि बुद्धिजीविनः विद्वांसः अर्थं ग्रहीष्यन्ति इति भावयामि। नमो नमः। धन्यवादः।